नमस्कारः। डीडी न्यूज़ वाहिन्या आरभमाणस्य नूतन पदक्षेपस्य साक्षीभूतानां भवतां सर्वेषां स्वागतम्। अहमस्मि ज्योतिः, मया साकं विद्यते सुनीलजोशी। अहमपि संस्कृतवार्तावल्याः अस्मिन् प्रथमे अंके भवतीनां च हार्दिकम् अभिनन्दनं व्याहरामि। नानादेशेषु प्रवर्तमानाभिः साप्ताहिकमुख्यवार्ताभिः संस्कृतजगतः कैश्चित् मुख्यघटनाक्रमैः भाषाज्ञानेन संस्कृतसम्बद्धैः मनोरञ्जककार्यक्रमैः चलच्चित्रसमीक्षाभिश्च भवतां मनोविनोदनाय कल्पते अयं कार्यक्रमः। ज्योतिः, नूतनोऽपि कार्यक्रमोऽयं प्रयत्नश्च नानाजनैः स्वीयशुभकामनाभिः अभिनन्दितः। अवसरमेनम् अवलम्ब्य वार्तावल्याः शुभप्रवर्तनाय अहं सर्वविधसाफल्यम् अभिकाङ्क्षे। Sanskrit is taught in 254 universities across the world. Sanskrit is the language that binds all our Bharatiya languages. While people talk of linguistic diversity, what Sanskrit does is it brings about linguistic unity. German and Sanskrit have striking similarities. And it's also a fact that the German universities offer the best of Sanskrit learning, teaching and research outside India in the whole world. भाषा स्वयं में इतनी प्रबल है और इतनी सशक्त है कि इसे सुनने से ही व्यक्ति जो है वो प्रसन्न हो जाता है। नृत्य के विषय में तो संस्कृत हमारी पूरी पृष्ठभूमि है। संस्कृत एक तरीके से कुंजी है। संस्कृत भाषा अस्माकं मूल भाषा, संस्कृत भाषा अस्माकं संस्कृतेः भाषा, संस्कृत भाषा भगवतः भाषा। दुनिया की कई भाषाओं की जननी है संस्कृत भाषा। संस्कृत भाषा में वार्तावली शुरू हो रही। संस्कृत भाषा को जीवित रखना है और इसी माध्यम से ये काम संपन्न होगा। भवतु मंगलम। सुनील, अधिगताः शुभ संदेशाः। तर्हि कार्यक्रमोऽपि अयं शुभकारिणा सुभाषितेन आरभ्यते। संस्कृत ज्ञान भाण्डारस्य मणिभूतमस्ति सुभाषितम्। इदं खलु आबाल वृद्धान् सर्वानपि तोषयति, पोषयति, योजयति, बोधयति च। तर्हि आदौ प्रस्तूयते सुभाषितम्। दानं भोगो नाशः तिस्रो गतयो भवन्ति वित्तस्य यो न ददाति न भुङ्क्ते तस्य तृतीया गतिर्भवति। दान, उपभोग और विनाश, ये वित्त की 3 गतियां कही जाती हैं। जो न दान देता है और न ही इसका उपभोग करता है, वह तीसरी गति को प्राप्त करता है। ज्योतिः, वयं स्वकीय दर्शकान् एतत् सूचयितुम् इच्छामः यत् अद्यैव थाईलैंड देशे विश्व संस्कृत सम्मेलनम् आरब्धम्, यत्र हि विविधदेशेभ्यः नैके संस्कृतानुरागिणः समवेताः सन्ति। आम्, अत्रावसरे तत्र गता अस्माकं वार्ताहरा सकलभट्टः तत्रत्यं वृत्तान्तं प्रस्तौति। शृण्मस्तावत् बैंकॉकतः। अहमपि वार्तावली दर्शकानाम् अभिनन्दनं करोमि। एतन्मे भागधेयं यत् अहम् अत्र प्रवर्तमानस्य सम्मेलनस्य विवरणं दूरभाषेण प्रस्तौमि। आज यहाँ बैंकॉक में, जो कि थाईलैंड की राजधानी है, भारत की विदेश मंत्री श्रीमती सुषमा स्वराज ने 16वें संस्कृत अंतर्राष्ट्रीय सम्मेलन का उद्घाटन किया। उद्घाटन समारोह में दुनिया भर से आए हुए तकरीबन 600 इंटरनेशनल संस्कृत स्कॉलर्स मौजूद थे। इससे सबसे सुंदर बात जो आज के इस उद्घाटन समारोह में देखने को मिली, श्रीमती सुषमा स्वराज जी ने अपनी जो कीनोट एड्रेस था वो संस्कृत में दिया। संस्कृतम केवल भाषा तद किंचन जीवन दर्शन सर्वसमावेशक चिंतनं संस्कृतस्य किंचन अपूर्व वैशिष्ट्यम्। संस्कृतस्य संस्कृति नाम सर्वसमावेशिका संस्कृति। कुटुंबे यथा परस्पर प्रीति, विश्वास, सामरस्यं, पारस्परिकता, पूरकता च भवति, तथैव विश्वकुटुम्बे अपि विविधदेशानां मध्ये, विविधसमाजानां मध्ये, विविधमतसम्प्रदायानां मध्ये च समन्वये सामरस्यं च अपेक्षितम्। अतः अद्य तदर्थम् उत्कृष्टसाधनभूतस्य संस्कृतस्य महत्तरा आवश्यकता अस्ति। भारतीय सांस्कृतिक संबंध परिषद ICCR विश्व संस्कृत पुरस्कारस्य निर्णयम् अकरोत्।
अयं पुरस्कारः तेभ्यः विदेशीयविद्वद्भ्यः दास्यते ये संस्कृतभाषायाः क्षेत्रे उल्लेखनीयं योगदानं कृतवन्तः। एतेन पुरस्कारेण सह 20,000 अमेरिकी डॉलर धनराशि अपि च किञ्चन प्रमाणपत्रं दास्यते। एतद् अतिरिच्य भारतीय सांस्कृतिक संबंध परिषदं द्वारा विदेशीय विदुषाम् उत्कृष्टकार्याणाम् अभिज्ञानाय तादृशेषु द्वयोः कृते अध्येतृवृत्ति फेलोशिप् प्रदानस्य योजना अस्ति। सकलभट्ट विषयान् अतिरिच्य अत्र इदमपि अवधेयं यत् संस्कृतं कथं व्यावहारिकं स्यात् अस्मिन् तथ्ये अपि तत्र सविशेषं प्रयत्यते। पश्यतु, अद्यत्वे संस्कृतं कथं विश्वपटले सुप्रतिष्ठाम् आवहति, कथं च इयं भाषा अद्यापि भारतीयान् वैदेशिकांश्च कुटुम्बत्वेन निबध्नाति। सत्यमुक्तं सुनील। आगम्यतां सर्वप्रथमं तावत् वार्तावली कार्यक्रमेण सह भवतां सर्वेषां परिचयं कारयामः। कार्यक्रमेऽस्मिन् अद्वितीयाः अनुपमाः मार्मिकाश्च 4 प्रभागाः वर्तन्ते। आशास्यते यत् भवन्तोऽपि कार्यक्रमेण अमुना मोदम् अधिगमिष्यन्ति। गणिताद्धृताः इमे प्रभागाः सन्ति केन्द्रजः, त्रिज्या, व्यासः, परिधिश्च। तत्रादौ केन्द्रजः। विश्वव्याप्तिक्षमे अस्मिन् केन्द्रज प्रभागे देशीयाः वैदेशिक्यश्च प्रमुखाः साप्ताहिकवार्ताः प्रस्तूयन्ते। प्रधानमंत्री नरेंद्र मोदी मन की बात कार्यक्रम माध्यमेन राष्ट्रवासिभिः समभाषत। प्रधानमन्त्रिणा पर्यटन क्षेत्रे भारतस्य असीम संभावनां विश्वयोग दिवसावसरे विश्वस्मिन् विश्वे उत्साहं जनसहभागित्वं चाभिलक्ष्य प्रसन्नता प्रकटिता। अपि च श्री मोदी जनसुरक्षा योजना, प्रावृज्जल संरक्षणार्थं जन्यरोग, गृहस्वच्छता, कन्या संरक्षणादि विषयेषु विस्तरेण परिचर्चितवान्। केन्द्रीय मन्त्रिमण्डलेन लोकनायक जयप्रकाश नारायणस्य स्मृतौ बिहारे एकस्य स्मारक भवनस्य निर्माण प्रस्तावाय स्वीकृतिः प्रदत्ता। मन्त्रिमण्डलेन देशे अभिनवानां शरणां भारतीय प्रबन्धन संस्थानानाम् उद्घाटनाय अपि स्वीकृतिः प्रदत्ता। एतदतिरिच्य उच्चस्तरीय लौहायस्क निर्याताय अपि अभिस्वीकृतिः अधिगता। देशस्य पौरक्षेत्रेषु सुनियोजित विकासाय, आधारभूत संरचनायाश्च परिष्काराय प्रशासनेन विहितः सुमहान् पदक्षेपः। प्रधानमन्त्रिणा नरेंद्र मोदिना उन्नत नगर विकास योजनायाः शताब्दस्यास्य 22 वर्षं यावत् सर्वेभ्यः आवास योजनायाः अटल मिशनेति योजनायाश्च आरम्भो विहितः। कौशल विकासाय देशस्य प्रथमः विश्वविद्यालयः बिहार राज्ये स्थापयिष्यते पटनायां। केन्द्रीय कौशल विकासोद्यम विभागीय मन्त्रिणा राजीव प्रताप रूडिना प्रोक्तं यत् आगामि 5 वर्षेषु 30 कोटिमिताः युवानः प्रशिक्षयिष्यन्ते। प्रशासनेन लखवी विमुक्ति विषये संयुक्त राष्ट्रे पाकिस्तान विरोधि प्रस्तावं पुरस्कृत्य चीन देशस्य निषेधाधिकार प्रयोगम् अभिलक्ष्य चिन्ता प्रकाशिता अस्ति। भारतेन मुम्बय्याक्रमणानां षड्यन्त्रकारिणः जकी उर रहमान लखविनः विमोचनाय पाकिस्तानं विरुध्य अनुशासनात्मक पदक्षेपार्थं संयुक्त राष्ट्रे एकः प्रस्तावः विहितः आसीत्। विदेशमन्त्री सुषमा स्वराजः एम पासपोर्ट इति पारगमनानुज्ञापत्र सेवां समारभत। सेवेयम् आरक्ष्य सत्यापनाय विनिर्मितं दूरभाषीय तन्त्रं वर्तते। भारतीय रिजर्व बैंकेन 25,200 वर्षात् प्राक् मुद्रितानां मुद्रापत्राणां परिवर्तनस्य समयसीमा संवर्ध्य दिसम्बर मासस्य 31 दिनाङ्कः अन्तिमतिथित्वेन निर्धारितः। नेपाले विनाशकारी भूकम्पेन ध्वस्तक्षेत्राणां पुनर्निर्माणाय भारतम् $1 मुद्रात्मक साहाय्य राशिं प्रदातुम् उद्घोषयत्। काठमाण्डुनगरे दातृसम्मेलनं सम्बोधयन्ती विदेशमन्त्रिपदारूढा सुषमा स्वराजः अवोचत् यत् भारतं प्रतिवेशिनो नेपालदेशस्य सर्वसम्भव साहाय्यं विधास्यतीति। अन्ताराष्ट्रिय योग दिवसावसरे भारतेन गिनीज विश्व कीर्तिमानद्वयं स्थापितम्। प्रथमं बृहत्तम योग कक्षायै, अपरं च कार्यक्रमे 84 देशानां नागरिकाणां सहभागित्वाय।
मुम्बय्यां मलाडक्षेत्रे लक्ष्मीनगर कच्ची बस्ती स्थले विषाक्त मद्यपानात् मृत्युमुपगतानां संख्या एधित्वा 100 संवृत्तास्ति। सर्वोच्च न्यायालयेन उत्तरप्रदेशस्य शाहजहांपुर जनपदे पत्रकारस्य जगेन्द्र सिंहस्य तथोक्त हत्या प्रकरणस्य अन्वीक्षणं केन्द्रीयान्वीक्षणाभिकरणेन विधापयितुं प्रस्तुतां जनहित याचिकामेकाम् अभिलक्ष्य केन्द्र राज्य शासनाभ्यां प्रेस काउन्सिल इति परिषदे च प्रपत्रमेकं प्रेषितमस्ति। सर्वोच्च न्यायालयस्य आदेशम् अनुपालयन्ती CBSE इति केन्द्रीय माध्यमिक शिक्षा परिषद AIPMT इति अखिल भारतीय आयुर्विज्ञान प्राक् परीक्षां जुलाई मासस्य 25 दिवसे पुनः विधापयितुं निर्णयिषीत्। मिशनरीज ऑफ चैरिटीज संस्थायाः प्रमुखा 61 वर्षीया सिस्टर निर्मला कोलकातायां प्राणान् अत्यजत्। सिस्टर निर्मलायाः जीवनं निर्धनानां वञ्चित जनानां च सेवायै समर्पितम् आसीत्। दक्षिण पश्चिमीय प्रावृट् जुलाई मासस्य 15 दिनाङ्कात् प्रागेव समस्तेऽपि देशे सक्रिया सञ्जाता। गतदिने प्रावृट् पश्चिम राजस्थानस्य शेषभागेष्वपि सम्प्राप्ता। उत्तराखण्डे दिनत्रयात् अनारतवृष्टिकारणात् चतुर्धामयात्रापि अवरुद्धा जाता। म्यांमार देशे सैन्य निषेधाधिकारः साम्प्रतम् अनुवर्तिष्यते। संविधाने सैन्य विशेषाधिकार सम्बन्धिनं वीटो इत्यधिकारं निरस्तीकर्तुं विपक्ष नेत्र्या आंग सान सू क्या संसदि समानीतः संशोधन प्रस्तावः बहुमताभावे नाभ्युपगतः। वार्तावल्याः द्वितीय भागस्य नाम वर्तते त्रिज्या। अत्र हि विविध विषयेषु संस्कृतज्ञैः सह संवादाः विधीयन्ते। नीत्यायोग सदस्येन डॉक्टर बिबेक देवरॉय महोदयेन सह अस्माकं वार्ताहरा मंगला कवठेकरः अचिरमेव संवादं साधितवती। ख्यातनामा अर्थशास्त्रज्ञः डॉक्टर बिबेक देवरायः नीत्यायोगस्य सम्मान्यः सदस्यो वर्तते। अर्थशास्त्रस्य गहनाध्ययनेन साकमेव तेन स्वीयां संस्कृताभिरुचिम् अनुसृत्य महती संस्कृतसेवापि विहितास्ति। वेदोपनिषद्वाङ्मयं, पुराणग्रन्थाः, श्रीमद्भगवद्गीता च तस्य अनूदितकृतिषु अन्यतमस्थानम् आवहन्ति। आंग्ल संस्कृत भाषे अवलम्ब्य डॉक्टर बिबेक देवराय वर्येण ऋग्वेदः भाषान्तरितः। प्रस्तूयते अत्र तेन सह साधितः विशेष संवादः। नमस्कारः। दूरदर्शनस्य वार्तावली पक्षतः सर्वप्रथम भवते स्वागतं व्याहरामि बिबेक देवराय महोदय। ज्ञातुम् इच्छामि संस्कृतं प्रति भवतः प्रगाढाभिरुचिं तज्ञतां च अवेक्ष्य मम औत्सुक्यं किञ्चित् परिवर्धितं। तर्हि संवादमाध्यमेन भवता सह अस्मिन् विषये किमपि ज्ञातुम् इच्छामि। सर्वप्रथमं तावत् पृच्छते मया, संस्कृतस्य अध्ययनं भवता कथं कृतं, कथं वा एतदर्थं भवान् प्रवृत्तः? नमो नमः, धन्योऽस्मि। I am an economist. So sometimes people find it a little bit strange that I'm interested in Sanskrit. I have never formally studied Sanskrit. About 30 years ago, I came upon two shlokas. The first shloka is from Valmiki Ramayanam and the second shloka is from Meghdootam. Meghdootam. Valmiki says, Vidyut pataka savalaka mala shailendra kuta kriti sannikasha garjanti megha samudirna nada matta gajendra iva sanyugastha. Sadhu. In Meghdootam, right towards the beginning, the Kalidasa says, Asharasya prathama devase meghamashlishtha sanum vaprakrira parinata gaja prekshaniyam dadashya. And it struck me, here are two poets talking about clouds, comparing them to elephants. But Rama, who is wanting to fight, in that case the clouds are being compared to elephants that are fighting. And the Yaksha, who is pining for his beloved, in that case the clouds are being compared to elephants that are playing. Mm-hmm. And somehow it just occurred to me that if I do not read this literature,
I am missing out on life. And that is how, in a way, my journey started about 30 years ago, gradually. भवता वेदाः उपनिषदः पुराणानि च अपि अनुदितानि आङ्ग्लभाषायां को वा तदर्थं हेतुः अनुवादकार्यस्य? I met a publisher who was my publisher for publishing books on economics. He says, you have begun to read the Puranas, which I had begun to read because after having read the Ramayana and the Mahabharata in detail, I had begun to read the Puranas. He said there is no satisfactory rendering of the Puranas in English. So why don't you do abridged translation of the Puranas for young people? So I did the Puranas, the 19 Mahapuranas, and did the Vedas and did the 11 major Upanishads. That is how this happened, completely by chance in a way. एतत् सर्वमपि भवता अनुदितं. कथम् एतद् विषयकं गहनाध्ययनं भवता कृतम्? After the Vedas, Puranas and Upanishads, let me go off on a tangent and tell you a story. One day the same publisher told me that the Vedas are doing very well. I now want to do an unabridged translation of the Rig Veda with the Sanskrit on one side and the English on the other side. Ubhay Bhashikam. So then I did a book called Sarama and Her Children, which is on attitudes to dogs in Hindu texts. When I began to read for Sarama, which is, let us say, around 2004-2005, that is when my Sanskrit began to become better. And I think purely as a translator, it improved enormously by the time I did the Bhagavad Gita. Bhagavad Gita ग्रन्थोऽपि भवता अनुदितः, तदपि आङ्ग्लभाषायाम्. एष ग्रन्थः साम्प्रतिके काले किमपि उपदिशति अस्मभ्यम्? I think the Bhagavad Gita is a text where once you begin to read the Bhagavad Gita, you change, I change, we change in different ways. You read the Bhagavad Gita and you will find your own answer to whatever your question is. भवता अर्थशास्त्रम् अधीतम् इति मया अवगम्यते. अहम् एवं पृच्छामि, अर्थशास्त्रस्य अवगमाय भवतः संस्कृताध्ययनं कथं सहायकं सिद्धम्? There is a lot of Sanskrit literature that is actually on economics. And I'm not talking only about Arthashastra. The entire section in the Mahabharata, particularly Shanti Parva and Anushasan Parva, where Bhishma is instructing Yudhishthira lying down on his bed of arrows, that is nothing but economics in a very, very broad sense. इदमपि कथ्यते यत् सङ्गणकार्थं भाषेयम् अतीव उपयुक्ता. किमेतत् सत्यं मन्यते भवता? Sanskrit is a very grammatic language. In that sense, it's a very scientific language. So anything that is a scientific in that sense is very amenable because the principles are very clear. The language is actually a phonetic language. Because the principles are very clear, it is very easy for a computer to understand it. संस्कृतेन भवान् स्वीयम् अतिप्रियं कमपि श्लोकम् उत वा मन्त्रम् उत वा सूक्तम् अत्र प्रस्तोतु इति प्रार्थये. कथं ज्ञानम् अवाप्नोति कथं मुक्ति भविष्यति भोगाः न भुक्ता वयमेव भुक्ता तपो न तप्तं वयमेव तप्ता कालो न यातो वयमेव याता तृष्णा न जीर्णा वयमेव जीर्णा. अतीव उत्कृष्टमेदं. नीत्यायोगस्य सदस्येन विवेकदेवराय महाभागेन सह एषः संवादः मया साधितः. अर्थशास्त्रपारङ्गतः असौ, तदापि लीलया तेन संस्कृतभाषा आत्मसात् कृता इति नूनम् अस्माकं सर्वेषां कृते अतीव प्रेरणास्पदमस्ति. अहं वार्तावली पक्षतः हार्दिकं धन्यवादं व्याहरामि. नमस्कारः. संस्कृत ज्ञान निधेः विविध भाषासु नाना विषयेषु च या व्याप्तिः वर्तते तां व्याप्तिम् अवलोकयामः व्यासः इत्याख्ये प्रभागे. भवन्तः तु जानन्ति एव यत् संस्कृतम् अन्यभाषाभिः सह अपि सम्बद्धं वर्तते. अरबी, फारसी इत्यादि भाषाभिः सह संस्कृतसम्बन्धम् आश्रित्य अद्यतनः कार्यक्रमोऽयं प्रवर्तते.
अग्रे सरामस्तावत् तृतीयं प्रभागं प्रति। भाषा जो है वो अभिव्यक्ति का अपूर्ण माध्यम है और हर भाषा का अपना परिवार होता है। फारसी और संस्कृत और जर्मन ये एक ही परिवार की भाषाएं हैं, लेकिन अरबी को हम कहते हैं ये सेमेटिक भाषा है। तो हो सकता है कि भाषाई अंतर संबंध बहुत ना हो, लेकिन जो मेरा अपना जो अपनी रुचि है वो थी रिलीजियस स्टडीज़, धर्मों की स्टडी, धर्मों का अध्ययन। उसमें हमने पाया कि बहुत सी बातें जो अरबी में कही गई हैं वही हिंदी के संस्कृत के धर्म ग्रंथों में कही गई हैं। बहुविध शब्द क्रीडाः वाक्चातुर्यं वा संस्कृतस्य वैशिष्ट्यं। भवता सत्यमुक्तं। संस्कृतकाव्ये अर्थगाम्भीर्यं तु वर्तते एव, सममेव शब्दचमत्कारोऽपि बहुविधः दृश्यते। अत्र तु कवयः शब्दैः सह अपि क्रीडन्ति। पश्यन्तु तावत् निदर्शनमेकम्। कक्खगौघाङचिच्छौजा झांज्यों टौठी डडढण तथोदधीन पफर्बाभीर मयूरिल्वाशिषां सह। वह जो पक्षियों का प्रिय है, जिसकी बुद्धि शुद्ध है, जो औरों की शक्ति का हरण करने में विशेषज्ञ है, शत्रुओं का संहार करने में अग्रणी है, दृढ़ निर्भय समुद्र को भरने वाला कौन है? यही माया का राजा है, संकट निवारक वरदानों का अपार भंडार है। वार्तावल्याः चतुर्थ प्रभागोऽस्ति परिधि। अत्र हि संस्कृत जगतः केचन क्रियाकलापाः प्रदर्श्यन्ते। अद्यतने भागे अस्मिन् संस्कृत संगीत संबद्धः कश्चित् मनोरञ्जकः कार्यक्रमः प्रस्तूयते। ज्ञेयता हि संस्कृतस्य अद्वितीयं तत्त्वं वर्तते। मध्यप्रदेशस्य एकेन ध्रुव इति नाम्ना ख्यातेन युव संस्कृत वाद्यवृन्देन शंकराचार्यस्य चर्पट पंजरिका स्तोत्रं सुमधुरतया गीतम्। दिनमपि रजनी सायं प्रातः शिशिरवसन्तो पुनरायाति कालः क्रीडति गच्छति आयुः कालः गच्छति आयुः तदपि न मुञ्चति आशावायुः कालः क्रीडति गच्छति आयुः तदपि न मुञ्चति आशावायुः तदपि न मुञ्चति आशावा। भज गोविन्दं भज गोविन्दं गोविन्दं भज गोविन्दं भज गोविन्दं अग्रे वह्निः पृष्ठे भानुः पृष्ठे भानुः रात्रौ उच्चमुख समर्पितचारुः अग्रे वह्निः पृष्ठे भानुः
भवन्तः इदानीं मंजिल इति हिंदी चलचित्रस्य अन्यतमगीतस्य काश्चन पङ्क्तिः श्रोष्यन्ति। इमाः श्रुत्वा भवद्भिः सम्पूर्णस्य अस्य गीतस्य संस्कृतानुवादः अस्मभ्यं जुलाई मासस्य 7 दिनाङ्कं यावत् प्रेषणीयः। किं सम्पूर्णस्यापि गीतस्य? आम्, सम्पूर्णस्यापि गीतस्य। झिम झिम गिरे सावन, सुलग सुलग जाए मन, भीगे आज इस मौसम में, लगी कैसी अगन। झिम झिम गिरे सावन, सुलग सुलग जाए मन, भीगे आज इस मौसम में, लगी कैसी अगन। एतदासीत् मंजिल चलचित्रस्य गीतं विशुद्धमौलिकानुवाद प्रेषकस्य नाम छायाचित्रेण सह जुलाई मासस्य 12 दिनाङ्के अस्मिन्नेव कार्यक्रमे प्रदर्शयिष्यते। अस्माकं अन्तर्जालीयं सम्पर्कसूत्रं विद्यते ddnews4sanskrit@gmail.com। सममेव पत्रप्रेषणाय अस्मदीया सङ्केतावली अस्ति। कक्षक्रमाङ्कः 18+400 DD न्यूज़ टावर बी, दूरदर्शन भवनं, मंडी हाउस, नवदिल्ली। अत्र हि भवन्तः भवत्यश्च अस्माभिः साकं सम्पर्कं संस्थाप्य अस्मभ्यं स्वविचारान् अपि ज्ञापयितुम् अर्हन्ति। अद्यतनं वार्तावली संस्करणं सम्प्रति समाप्नोति। अभिनवाम् एनां वार्तावलीम् अधिकृत्य भवतां प्रतिक्रियाः औत्सुक्येन प्रतीक्ष्यन्ते। आगामी रविवासरे पुनर्मेलिष्यामः। तावदवधये शुभमस्तु। नमस्कारः।